अथ च यावतार्धेन नभो वीथ्यां प्रचरति तं कालमयनमाचक्षते। अथ च यावन्नभो मण्डलं स ह द्यावा पृथिव्योर्मण्डलाभ्यां कास्नर्येण सह भुञ्जीत तं कालं संवत्सरं परिवत्सरमिडा वत्सर मनुवत्सरं वत्सरमिति भानोर्मान्द्यशेघ्र यम गतिभिः समामनन्ति। एवं चंद्रमा अर्क गभस्तिभ्य उपरिष्टा लक्षयो जनत उपलभ्यमानोर्कस्य संवत्सर भुक्तिं पक्षाभ्यां मास भुक्तिं सपादरक्षाभ्यां दिनेनैव पक्षभुक्तिं व्यचारी द्रुत तरगमनो भुङ्क्ते। अथ चापुर्यमाणाभिश्च कलाभिरमराणां क्षीयमाणाभिश्च कलाभिः पितॄणा महोरात्राणि पूर्वपक्षा परपक्षाभ्यां वितन्वानः सर्वजीवनिवः प्राणो जीवश्चैकमेकं नक्षत्रं त्रिंशता मुहूर्तैर्भुङ्क्ते। य एष षोडशकलः पुरुषो भगवान् मनोमयो मृतमयो देव पितृमनुष्य भूत पशु पक्षी सरीसृप विरुधां प्राणाप्यायन शीलत्वात् सर्वमय इति वर्णयन्ति। तत उपरिष्टात् 3,00,000 योजनतो नक्षत्राणि मेरुं दक्षिणेनैव कालायन ईश्वर योजितानि सह भिजिताष्टाविंशतिः। तत उपरिष्टादुशना 2,00,000 योजनत उपलभ्यते पुरतः पश्चात् सहैव वार्कस्य शीघ्र यमान्द्य साम्याभिर्गतिभिर् कवच्चरति लोकानां नित्यदानुकूल एव प्रायेण वर्ष यश्चारेणानुमीयते स वृष्टिविष्टं भ ग्रहोपशमनः। उशनशा बुधो व्याख्यातस्तत उपरिष्टाद 2,00,000 योजनतो बुधः सोमसुत उपलभ्यमानः प्रायेण शुभ कृद्य दार्काद व्यतिरिच्येत तदा दीवात प्रायानावृष्ट्या धिभयमांशते। अत ऊर्ध्व मंकारकोऽपि योजन लक्ष द्वितीय उपलभ्यमानस्त्रिभिस्त्रिभिः पक्षैरेकैककशौ राशिं द्वादशा नुभुङ्क्ते। यदि न वक्रेणाभिवर्तते प्रायेण शुभग्रहो घशंशः। तत उपरिष्टाद 2,00,000 योजनान्तर गतो भगवान् बृहस्पतिरेकस्मिन् राशौ परिवत्सरं चरति। यदि न वक्रः स्यात् प्रायेणानुकूलो ब्राह्मणकुलस्य। तत् उपरिष्टाद्यौ जनलक्षद्वाय प्रतीयमानः शनैश्चर एकैकस्मिन् रासौ 30 मासान् विलम्बमानः सर्वानेवानुपर्येति तावद्भिर्नुवत्सरैः प्रायेण हि सर्वेषां शान्तिकरः। तत् उत्तरस्मादृशय 11,00,000 योजनान्तर उपलभ्यन्ते य एव लोकानां शमनुभावयन्तो भगवतो विष्णोर्यत् परमं पदं प्रदक्षिणं प्रक्रमन्ति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे ज्योतिश्चक्रवर्णने 22ोऽध्यायः। अथ 23ोऽध्यायः। श्रीशुक उवाच अथ तस्मात् परतस्त्र 11,00,000 योजनान्तरतो यत्तद्विष्णोः परमं पदम् भिवदन्ति यत्र महाभागवतो ध्रुव औत्तानपादिर् अग्निन्द्रेण प्रजापतिना कश्यपेन धर्मेण च समकालयुग्भिः स बहुमानं दक्षिणतः क्रियमाण इदानीमपि कल्पजीविनामाजीव्य उपास्ते तस्येहानुभाव उपवर्णितः। स हि सर्वेषां ज्योतिर्गणानां ग्रहनक्षत्रदीनां निमिषेण व्यक्तरन् हर्षा भगवता कालेन भ्राम्यमाणानां स्थाणुरिवा वष्टम्भ ईश्वरेण विहितः शश्वत भाषते। यथा मेढिस्तंभ आक्रमण पशवः संयोजितास्त्रिभिस्त्रिभिः शवनैर्यथा स्थानं मण्डलानि चरन्त्येवं भगणा ग्रहादय एतस्मिन्तर बर्हियोगेन कालचक्र आयोजिता ध्रुवमे वावलम्ब्य वायुनोदीर्यमाणा आकल्पान्तं परिचंक्रमन्ति नभसि यथा मेघाः शेनादयो वायुवशाः
कर्मसारथयः परिवर्तन्ते एवं ज्योतिर्गणाः प्रकृति पुरुष संयोगानुगृहीताः कर्मनिमृतगतयो ध्रुवि न पतन्ति। केचनेतज्ज्योतिर्नीकं शिशुरमारसस्थानेन भगवतो वासुदेवस्य योगधारणाया मनुवर्णयन्ति। यस्य उच्छाग्रे वाकशिरसः कुण्डली भूतदेहस्य ध्रुव उपकल्पितस्तस्य लाङ्गूले प्रजापतिरन् गिरीन्द्रो धर्म इति पुच्छमूले धाता विधाता च कट्यां सप्तर्षयः तस्य दक्षिणा वर्तकुण्डली भूतशरीरस्य यानि युधगयनानि दक्षिणपार्श्वे तु नक्षत्रा युपकल्पयन्ति दक्षिणायनानि तु सव्ये यथा शिशुमारस्य कुण्डला भोग सन्निवेशस्य पार्श्वयोरुभयोरप्यवयवाः समसंख्या भवन्ति। पृष्ठे त्यजवीथि आकाशगङ्गा चोदरतः पुनर्वशुपुष्यो दक्षिण वामयोः श्रोण्यो रात्रश्लेष च दक्षिण वामयोः पश्चिमयोः पादयोरभिजिदुत्तराषाढे दक्षिण वामनयोरनाशिकयोर यथासंख्यं श्रवणपूर्वाषाढे दक्षिण वामयोरलोचनयोरधनिष्ठामूलं च दक्षिण वामयोः कर्णयोरमघादिन्यष्ट नक्षत्राणि दक्षिणायनानि वामपार्श्ववङ्क्रिषु युञ्जीत तथैव मृगशीर्षादिन्युद गयनानि दक्षिणपार्श्ववङ्क्रीषु प्रातिलोम्येन प्रयुञ्जीथ शतभिष्ठा ज्येष्ठ स्कन्धयोर्दक्षिणवाम्नयोर्यशेत उत्तरा हनागवस्थिर्धराहनौ यमौ मुखेषु चाङ्गारकः शनैश्चर उपस्थे बृहस्पतिः कुकुदि वक्षस्यादित्यो हृदये नारायणो मनसि चन्द्रो नाभ्यामुषना स्तनयोरश्विनौ बुधः प्राणापानयो राहुर्गले केतवः सर्वाङ्गेषु रोमसु सर्वे तारागणाः। एतदु हैव भगवतो विष्णोः सर्वदेवतामयं रूपमहरः सन्ध्यायां प्रयतो वाग्यतो निरीक्षमाण उपतिष्ठेत नमो ज्योतिर्लोकाय कालायनाय निमिषां पतये महापुरुषाय विधीय महीति। गृहक्षतारामयमाधिदैविकं पापापहं मन्त्रकृतां त्रिकालं नमस्यतः स्मरतो वा त्रिकालं नश्येत तत्कालजमाशु पापम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे शिशुमारसंस्थानवर्णनं नाम त्रयोविंशोऽध्यायः। अथ चतुर्विंशोऽध्यायः। श्रीशुक उवाच अधस्तात् सवितुर्योजनायुते स्वर्धानुर्नक्षत्रवच्चरित्येके यो सावमरत्वं गृहत्वं चालभत् भगवत् अनुकम्पया स्वयं सुरापसदः संहिजेयो ह्य तदर्हस्तस्य तात जन्मकर्माणि चोपरिष्टाद् वक्ष्यामः। यदधस्तरणेरमण्डलं प्रतप तस्तद्विस्तरतो योजनायुतमाचक्षते 12,000 सोमस्य 13,000 राहुर्यः पर्वणि तदव्यवधानकृद्वेरानुबन्धः सूर्या चन्द्रमसा वभिधावति तन्निशम्यो भयत्रापि भगवता रक्षणाय प्रयुक्तं सुदर्शनं नाम भागवतं दयितवस्त्रं तत्तेजसा दुर्विषहं मुहुः परिवर्तमानमभ्यवस्थितो मुहूर्तमुद्विजमानश्च कितहृदय आरादेव निवर्तते तदुपरागमिति वदन्ति लोकाः। ततो धस्तात् सिद्धचारण विद्याधराणां सदनानि तावन्मात्र एव। ततो धस्ताद्यक्षरक्षः पिशाच प्रेतभूतगणानां विहाराजिरमन्तरिक्षं यावद्वायुः प्रवाति यावन्मेघा उपलभ्यन्ते। ततो धस्ताच्छत योजनानन्तर इयं पृथिवी यावद्धंशभा शस्येन सुपर्णादयः पतत् त्रिप्रवरा उत्पतन्तीति। उपवर्णितं भूमेर्यथा सन्निवेशावस्थानं वनेरप्यधस्ताद सप्त भुविवरा एकैकशौ
योजना युतान्तरेणायाम विस्तारेणोपकृप्ता अतलं वितलं सुतलं तलातलं महातलं रसातलं पातालम् इति। एतेषु हि बिलस्वर्गेषु सर्गादप्यधिककाम भोगेश्वर्यानन्द भूति विभूतिभिः सुसमृद्ध भवनोद्याना क्रीडविहारेषु दैत्य दानवका द्रवेया नित्य प्रमुदितारुणक्त कलत्रापत्य बंधु सुहृदनुचरा गृहपतय ईश्वरादप्य प्रतिहत कामा माया विनोदा निवसन्ति। येषु महाराज मयेन मायाविना विनिर्मिताः पुरो नानामणि प्रवर प्रवेक विरचित विचित्र भवन प्राकार गोपुर सभा चैत्य चत्वरायतनादिभिर्नागासुर मिथुन पारावत शुक सारिका कीर्ण कृत्रिम भूमिभिर्विवरेश्वर गृहोत्तमेः समलंकृताश्चकासति। उद्यानानि चातितरां मन इन्द्रियानन्दिभिः कुसुम फलस्तव कसुभग किशलय यावनतरु चिर विटप विटपिनां लतांगालिंगितानां श्रीभिः स मिथुन विविध विहंग मजलाशयानां मलजल पूर्णानां झष कुल्लो लंघन क्षुभित नीर नीरज कुमुद कुवलय कल्हार नीलोत्पल लोहित शतपत्रा दिवनेषु कृतनिकेतनानामेक विहाराकुल मधुर विविध स्वनादिभिरिन्द्रियोत्सवैर मरलोकश्रिय मतिशयितानि यत्र हवाव न भयमहोरात्रादिभिः कालविभागैरुपलक्ष्यते। यत्र हि महाहिप्रवर शिरोमणयः सर्वं तमः प्रबाधन्ते न वा एतेषु वसतां दिव्यौषधि रसायनान्न पानस्नानादिभिराधयो व्याधयो वली पलितजरादयश्च देह वैवण्य दौर्गन्ध्य स्वेदक्ल मग्लानिरिति वयोवस्थाश्च भवन्ति। न हि तेषां कल्याणानां प्रभवति कुतश्चन मृत्युर्विना भगवत्तेजश्चक्रापदेशात् यस्मिन् प्रविष्टे सुरवधूनां प्रायः पुंसवनानि भयादेव स्रवन्ति पतन्ति च। अथातले मयपुत्रोऽसुरो बलो निवसति येन ह वा इह सृष्टाः क्षणवतिर्मायाः काश्चनाद्यापि मायाविनो धारयन्ति यस्य च जृम्भमाणस्य मुखतस्त्रयः स्त्रीगणा उदपद्यन्त श्वैरिण्यः कामिन्यः पुंश्चल्य इतीया वै विलायनं प्रविष्टं पुरुषं रसेन हाटकाख्येन साधयित्वा स्वविलासावलोकनानुरागस्मित संलापोपगूहनादिभिः श्वैरं किल रमयन्ति यस्मिन्नुपयुक्ते पुरुष ईश्वरोऽहं सिद्धोऽहमित्य युतमहागजबल मात्मानमभिमन्यमानः कथते मदान्ध इव। ततो धस्ताद्वितले हरो भगवान् हाटकेश्वरः स्वपार्षदभूतगणावृतः प्रजापतिसर्गोपबृंहणाय भवो भवान्या सह मिथुनीभूत आस्ते यतः प्रवृत्ता सरित्प्रवरा हाटकीनाम भवयोर्वीर्येण यत्र चित्रभानुर्मातरिष्वना सा मिथ्यमान ओजसा पिबति तन्निष्ठयूतं हाटकाख्यं सुवर्णं भूषणेनासुरेन्द्रावरोधेषु पुरुषाः सह पुरुषीभिर्धारयन्ति। ततो धस्तात् सुतले उदारस्रवाः पुण्यश्लोको विरोचनात्मजो बलिर्भगवता महेन्द्रस्य प्रियं चिकीर्षमाणेनादितले
लब्धकायो भूत्वा वटुवामनरूपेण पराक्षिप्त लोकत्रयो भगवद् अनुकम्पयेव पुनः प्रवेशित इन्द्रादिष्व विद्यमानया सुसमृद्धया श्रियाभिजुष्टः स्वधर्मेण राधयस्तमेव भगवन्तमाराधनीयमपगत साध्वस आस्तेऽधुनापि नो एवै तत्साक्षात्कारो भूमिदानस्य यत्तद् भगवत्यशेषजीवनिकायानां जीवभूतात्मभूते परमात्मनि वासुदेवे तीर्थतमे पात्र उपपन्ने परया श्रद्धया परमादरस समाहितमनसा सम्प्रतिपादितस्य साक्षाद् पवर्गद्वारस्य यद्विल निलयेश्वर्यम् यस्य ह वाव क्षुत पतन प्रस्खल नादिषु विवशः सकृन्नामाभिगृह्णन् पुरुषः कर्मबन्धं न मञ्जसा विधुनोति यस्य हैव प्रतिबाधनं मुमुक्षवो अन्यथैवोपलभन्ते तद्भक्तानाम् आत्मवतां सर्वेषाम् आत्मन्यात्मद् आत्मतयैव न वै भगवान् नूनम मुष्यानुजग्राह यदुत पुनरात्मानुस्मृतिमूषणं मायामय भोगैश्वर्यमेवातनुतेति यत्तत् भगवता नाधिगतान्योपायेन याच्याच लेनापहृत स्वशरीरावशेषित लोकत्रयो वरुणपाशैश्च सम्प्रति मुक्तो गिरिदर्यां चापविद्ध इति होवाच नूनं बतायं भगवानर्थेषु न विष्णातौ यो साविन्द्रो यस्य सचिवो मंत्राय वृत एकान्ततो बृहस्पतिस्तम तिहाय स्वयं उपेन्द्रेणात्म आनमयाच्चतात्मनश्चाशिषौ नो एव तद्दास्य मतिगम्भीरवयसः कालस्य मनवन्तर परिवृत्तं कियल्लोकत्रयमिदम् यस्यानुदास्य मेवास्मत्पितामहः किल वव्रे न तु स्वपित्र्यं यदुता कुतो भयं पदं दीयमानं भगवतः परमिति भगवतो परते खलु स्वपितरि तस्य महानुभावस्यानुपथं मृजितकषायः को वास्मद्विधः परिहीन भगवदनुग्रह उपजिगमिषत इति तस्यानुचरित मुपरिष्टाद विस्तरिष्यते यस्य भगवान् स्वयं अखिल जगत् गुरुनारायणो द्वारि गदा पाणिर्वतिष्ठते निज जनानुकंपित हृदयो येनांगुष्ठेन पदा दशकंधरो योजनायुतायुतं दिग्विजय उच्चाटितः ततो धस्तात्तलातले मयो नाम दानवेन्द्र स्त्रीपुराधिपतिर्भगवता पुरारिणा त्रिलोकीशं चिकीर्षुणा निर्दग्ध स्वपुरस्त्रयस्तत्प्रसादालब्धपदो मायाविनामाचार्यो महादेवेन परिरक्षितो विगतसुदर्शनभयो महीयते ततो धस्तान् महातले काद्रवेयाणां सर्पाणां नैकशिरसां क्रोधवशौ नाम गणः कुहकतक्षक कालीय सुषेणादिप्रधान महाभोगवन्तः पतत्रिराजधिपतेः पुरुषवाहादन वरतमुद्विजमानाः स्वकलत्रापत्य सुहृतकुटुम्बसङ्गेन क्वचित् प्रमत्ता विहरन्ति ततो धस्ताद्रसातले दैतेया दानवाः वणयो नाम निवातकवचाः कालेया हिरण्यपुरवासिन इति विबुधप्रत्यनीका उत्पत्त्या महोजसौ महासाहसिनो भगवतः सकललोकानुभावस्य हरेरेव तेजसा प्रतिहतबलावलेपा विलेशया इव वसन्ति ये वै सरमयेन्द्रदूत्या वागभिर्मन्त्रवर्णाभिरिन्द्राद बिभ्यति
ततो धस्तात् पाताले नागलोकपतयो वासुकी प्रमुखाः शङ्खकुलिक महाशङ्ख श्वेत धनञ्जय धृतराष्ट्र शङ्खचूड कम्बलाश्वत रदेवदत्तादयो महाभोगिनो महामर्षा निवसन्ति येषामु ह वै 5,17,000,000 फणासु विरचिता महामणयो रोचिष्णवः पाताल विवरति मिरनिकरं स्वरोचिषा विधमन्ति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे राव्वादिस्थिति बिलस्वर्गमर्यादा निरूपणं नाम 24 अथ 25 श्रीशुक उवाच तस्य मूलदेशे 30 सहस्रान्तर आस्ते या वै कला भगवतस्तामसी समाख्यातानन्त इति सात्वतीया दृष्टिदृश्ययोः संकर्षण महमित्यभिमानलक्षणं यं संकर्षणमित्याचक्षते यस्येदं क्षितिमण्डलं भगवतोऽनन्तमूर्तेः सहस्रशिरष एकस्मिन्नेव शीर्षणि ध्रियमाणं सिद्धार्थ इव लक्ष्यते यस्य ह वा इदं कालेनोपसञ्जिहीर्षतो मर्ष विरचित रुचिर भ्रमद ध्रुवोरन्तरेण सांकर्षणो नाम रुद्र 11 व्यूहस्त्रयक्ष स्त्रीशिखं शूलमुतम्भयन्नुदतिष्ठत यस्याङ्घ्रिकमल युगलारुण विसदनख मणिषण मण्डलेष्वहिपतयः सह सात्वतर शभैरेकान्त भक्तियोगेनावनमन्तः स्ववदनानि परिस्फुरत्कुण्डल प्रभामण्डित गण्डस्थलान्यतिमनोहराणि प्रमुदितमनसः खलु विलोकयन्ति यस्यैव हि नागराजकुमार्य आशिष आशाशानाश्चार वंगवलय विलसित विशद विपुल धवल सुभग रुचिर भुज रजत स्तंभेष्वगुरुचंदन कुमकुम पंकानुलेपेन वलिम्पमानास्तद भीमर्शनोन्मथित हृदय मकरध्वजाश्वेष रुचिर ललितस्मितास्तदनुराग मद मुदित मद विघूर्णितारुण करुणावलोकनयन वदनारविन्दं सव्रीडं किल विलोकयन्ति स एव भगवाननन्तोऽनन्त गुणार्णव आदिदेव उपसंहृतामर्ष रोष वेगो लोकानां स्वस्तय आस्ते ध्यायमानः सुरासुरो रग सिद्ध गंधर्व विद्याधर मुनिगणैर नवरत मद मुदित विकृत विव्वल लोचनः सुललित मुखरिकामृते नाप्यायमानः स्वपार्षद विबुध यूथ पतीन परिम्ला नराग नवतुल सिकामोद मध्वासवेन माद्यन् मधुर करव्रात मधुर गीत श्रियं वैजयन्तीं स्वां वनमालां नीलवासा एककुण्डलो हलककुदि कृत सुभग सुन्दर भुजो भगवान् माहेन्द्रो वारणेन्द्र इव काञ्चनीं कक्षामुदार लीलो बिभर्ति य एष एव मनुश्रुतो ध्यायमानो मुमुक्षूणामनादिकालकर्म वासनाग्रथितमविद्यामयं हृदयग्रन्थिं सत्वरजस्तमोमयमन्तर्हृदयं गत आशु निर्भिनक्ति तस्यानुभावान् भगवान् स्वायम्भुवो नारदः सह तुम्बुरुणा सभायां ब्रह्मणः संश्लोकयामास उत्पत्तिस्थितलय हेतवोऽस्य कल्पाः सत्त्वाद्यः प्रकृतिगुणा यदीक्षया सन् यद्रूपं ध्रुवमकृतं यदेकमात्मन् नानाधात् कथमुह वेद तस्य वर्त्म मूर्तिं नः पुरुकृपया बभार सत्त्वं संशुद्धं सदसदिदं विभाति यत्र यल्लीलामृगपतिराददेन वद्या मादातुं स्वजनमनाश्युदारवीद्यः
यन्नाम श्रुतमनुकीर्तयेदकस्मात् आर्तो वा यदि पतितः प्रलम्भनाद्वा हन्त्यः सपदि नृणामशेषमन्यम् कं शेषात् भगवत आश्रयेन्मुमुक्षुः मूर्धन्यर्पितमणुवत्सहस्रमूर्ध्नो भूगोलं सगिरिसरित्समुद्रसत्त्वम् आनन्त्यादनिमितविक्रमस्य भूम्नः को वीर्याण्यधिगणयेत् सहस्रजिह्वा एवं प्रभावो भगवाननन्तो दुरन्तवीर्यो रुगुणानुभावः मूले रसायाः स्थित आत्मतन्त्रो यो लीलया क्ष्मां स्थितये बिभर्ति एता ह्येवेह नृभिः रूपगन्तव्या गतयो यथा कर्म विनिर्मिता यथोपदेश मनुवर्णिताः कामान् कामयमानेः एता वतीर्हि राजनपुंसः प्रवृत्तिलक्षणस्य धर्मस्य विपाक गतय उच्चावचा विसदृशा यथा प्रश्नं व्याचख्ये किमन्यत् कथयाम इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे भुविवर विद्युपवर्णनं नाम पञ्चविंशोऽध्यायः। अथ षड्विंशोऽध्यायः। राजोवाच महर्ष एतद्वैचित्र्यं लोकस्य कथमिति। ऋषिरुवाच त्रिगुणत्वात्कर्तुः श्रद्धया कर्मगतयः पृथक्विधाः सर्वा एव सर्वस्य तारतम्येन भवन्ति। अथेदानीं प्रतिषिद्धलक्षणस्याधर्मस्य तथैव कर्तुः श्रद्धाया वैषादृश्यात् कर्मफलं विसदृशं भवति या ह्यनाद्यविद्यया कृतकामानां तत्परिणामलक्षणाः श्रुतयः सहस्रशः प्रवृत्तास्तासां प्राचुर्येणानुवर्णयिष्यामः। राजोवाच नरका नाम भगवन् किं देशविशेषा अथवा बहिस्त्रिलोक्या आहोस्विदनन्तराल इति। ऋषिरुवाच अन्तराल एव त्रिजगत्यास्तु दिशि दक्षिणश्याम धस्ताद भूमेरु परिष्टाच्च जलाद्यस्यामग्निष्वात्तादयः पितृगणादिशि स्वानां गोत्राणां परमेण समाधिना सत्या एव शीश आशासानां निवसन्ति। यत्र ह वाव भगवान् पितृराजो वैवस्वतः स्वविषयं प्राप्तेषु स्वपुरुषैर्जन्तुषु सम्परेतेषु यथा कर्मावद्यं दोषमेवानुलङ्घित भगवच्छासनः सगणो दमं धारयति। तत्र हैके नरकानेकविंशति गणयन्ति अथ तांस्ते राजन्नामरूपलक्षणतो नुक्रमिष्यात् मस्ता मिश्रोन्ध तामिस्त्रो रौरवो महारौरवः कुम्भीपाकः कालसूत्रमसि पत्रवनं सूकर मुखमन्धकूपः कृमिभोजनः सन्दंस्तप्त सुरमिर्वज्र कण्टक शाल्मली वैतरणी पूयोदः प्राणरोधो विषसनं लालाभक्षः सार मेयादनमवीचिरयः पानमिति। किञ्च क्षारकर्दमो रक्षोगणभोजनः शूलप्रोतो दन्दशूको वटनिरोधनः पर्यावर्तनः सूचीमुखमित्यष्टा विंशतिर्नरका विविध यातना भूमयः। तत्र यस्तु परवित्तापत्य कलत्राण्यपहरति स हि कालपाशबद्धो यमपुरुषैरति भयानकैस्तामिस्त्रे नरके बलान्निपात्यते। अनशनान्नुदपान दण्डता डन सन्तर्जनादभिर्यातनाभिर्यात्यमानो जन्तुर्यत्र कश्मल मासादित एकदेव मूर्छामुपयाति तामिस्त्रप्रायै। एवमेवान्धतामिस्त्रे यस्तु वञ्चयित्वा पुरुषं दारादीनुपयुङ्क्ते यत्र शरीरी निपात्यमानो यातनास्थो वेदनया नष्टमतिर्नष्टदृष्टिश्च भवति यथा वनस्पतिर्वृश्च्यमान मूलस्तस्माद् अन्धतामिस्त्रं तमुपदिशन्ति।
यस्त्विह वा एतदहमिति ममेदमिति भूतद्रोहेण केवलं स्वकुटुम्बमेवानुदिनं प्रपुष्णाति स तदिह विहाय स्वयमेव तदशुभेन रौरवे निपतति। ये त्विह यथैवामुना विहिंसिता जन्तवः परत्र यमयात नामुपगतं त एव रुरवो भूत्वा तथा तमेव विहिंसन्ति तस्माद्रौ रवमित्याहु रुरुरिति सर्पादतिक्रूर सत्त्वस्यापदेशः। एवमेव महारौरवो यत्र निपतितं पुरुषं क्रव्यादा नाम रुरवस्तं क्रव्येण घातयन्तीयः केवलं देहंभरः। यस्त्विह वा उग्रः पशून् पक्षिणो वा प्राणत उपरन्धयति तमप करुणं पुरुषादैरपि विगर्हित ममुत्र यमानुचराः कुम्भीपाके तप्ततैले उपरन्धयन्ति। यस्त्विह पितृविप्रब्रह्मधृग सकालसूत्रसंज्ञके नरके अयुत योजन परिमण्डले ताम्रमये तप्तखले उपर्यधस्ताद अग्न्यर्काभ्यामति तप्यमाने भिनिवेशितः क्षुत्पिपासाभ्यां च दह्यमानान्तर्बहिः शरीर आस्ते शेते चेष्टते वतिष्ठति परिधावति च यावन्ति पशुरोमाणि तावद् वर्षसहस्राणि। यस्त्विह वै निजवेदपथादनापद्यपगतः पाखण्डं चोपगतस्तमसि पत्रवनं प्रवेश्य कषया प्रहरन्ति। तत्र हासावितस्ततो धावमान उभयतो धारैस्ताल वनासि पत्रैर्च्छिद्यमान सर्वाङ्गोः हतोऽस्मिति परमया वेदनया मूर्छितः पदे पदे निपतति स्वधर्मः पाखण्डानुगतं फलं भुङ्क्ते। यस्त्विह वै राजा राजपुरुषो वा अदण्डे दण्डं प्रणयति ब्राह्मणे वा शरीरदण्डं स पापी यान्नरके मूत्र सूकरमुखे निपतति। तत्रातिबलैर्विनिष्पिष्यमाणावयवो यथैवेहे क्षुखण्ड आर्तस्वरेण स्वनयन क्वचिन्मूर्छितः कश्मलमुपगतो यथैवेहा दृष्टदोषा उपरुद्धाः। यस्त्विह वै भूतानामीश्वरोपकल्पित वृत्तीनाम विविक्त परव्यथानां स्वयं पुरुषोपकल्पित वृत्ति विविक्त परव्यथो व्यथामाचरति स परत्रान्धकूपे तदभिद्रोहेण निपतति। तत्र हासौ तैर्जन्तुभिः पशुमृग पक्षि सरीसृपैर मशक यूका मात्कुण मक्षिकादिभिर्ये के चाभिद्रुग्धास्तैः सर्वतो भिद्रुह्यमानास्तमसि विहत निद्रा निवृत्तिर्लब्धावस्थानः परिकामति यथा कुशरीरे जीवः। यस्त्विह वा असंविभज्य स्नाति यत्किञ्चनोपनतं निर्मितपञ्चयज्ञो वायस संस्तुतः स परत्र कृमिभोजने रनकाधमे निपतति। तत्र शतसहस्रयोजने कृमिकुण्डे कृमीभूतः स्वयं कृमिभिरेव भक्ष्यमाणः कृमिभोजनो यावत्तद् प्रत्ताप्रहूतादोर निर्वेशमात्मानं यातयते। यस्त्विह वै स्तेयेन बलाद्वा हिरण्यरत्नादीनि ब्राह्मणस्य वापहरन्त्यन्यस्य वानापदै पुरुस्तममुत्र राजन् यमपुरुषा अयस्मयेर अग्निपिण्डेः सन्दशैस्त्वचि निष्कुशन्ति। यस्त्विह वा अगम्यां स्त्रियमगम्यं वा पुरुषं योषितविगच्छति तावमुत्र कषया ताडयन्तस्तिग्मया सूर्म्या लोहमय्या पुरुषमालिङ्गयन्ति स्त्रियं च पुरुषरूपया सूर्म्या। यस्त्विह वै सर्वाभिगमस्तममुत्र निरये वर्तमानं वज्रकण्टकशाल्मलीमारोप्य निष्कर्षन्ति। ये त्विह वै राजन्या राजपुरुषा वा अपाखण्डा धर्मसेतून् भिन्दन्ति ते सम्परेत्य वैतरण्यां निपतन्ति भिन्न मर्यादास्तस्यां
निरय परिखा भूतायां नद्यां यादो गणे ऋतस्ततो भक्ष्यमाना आत्मना न वियुज्यमानाश्चासुभिरुह्यमानाः स्वाघेन कर्मपाकमनुस्मरन्तो विणमूत्र पूयशोणित केशनखास्थि मेदो मांसवशा वाहिन्यामुपतप्यन्ते ये त्विह वै वृषलीपतयो नष्टशौचा चारनियमात् त्यक्तलज्जाः पशुचर्यामचरन्ति ते चापि प्रेत्य पूयविणमूत्र श्लेष्म मलापूर्णाणवे निपतन्ति तदेवाति विभत्सित मस्नन्ति ये त्विह वै स्वगर्दभ पतयो ब्राह्मणादयो मृगया विहारा अतीर्थे च मृगा निघ्नन्ति तानपि सम्पतेरान् लक्ष्यभूतान् यमपुरुषा इषुभिर्विध्यन्ति ये त्विह वै दाम्भिका दम्भयज्ञेषु पशूना विशसन्ति तान् मुष्मिल्लोके वै शसे नरके पतितान् निरयपतयो यातयित्वा विशसन्ति यस्त्विह वै सवर्णां भार्यां द्विजोरेतः पाययति काममोहितस्तं पापकृतममुत्र रेतः कुल्यायां पातयित्वा रेतः सम्पाययन्ति ये त्विह वै दस्यवो अग्निदा गरदा ग्रामान् सार्धान् वा विलुम्पन्ति राजानो राजभटा वा तांश्चापि हि परित्येय यमदूता वज्रदंष्टाः स्वानः 720 सरभशं खादन्ति यस्त्विह वा अनृतं वदति साक्ष्ये द्रव्यविनिमये दाने वा कथञ्चित् स वै प्रेत्य नरके विचिमत्यधः शिरा निरवकाशे योजनशतोच्छ्रायाद गिरिमूर्ध्नः सम्पात्यते यत्र जलमिव स्थलमस्म पृष्ठमवभासते तदवीचि मत्तिरशो विशीर्यमाण शरीरो न म्रियमाणः पुनरारोपितो निपतति यस्त्विह वै विप्रो राजन्यो वैश्यो वा सोमपीठस्तत्कलत्रं वा सुरां व्रतस्थोऽपि वा पिबति प्रमादतस्तेषां निरयं नीतानामुरसि पदाक्रम्याश्ये वह्निना द्रवमाणं कार्ष्णायसं निशिचन्ति अथ च यस्त्विह वा आत्मसंभावनेन स्वयमधमो जन्म तपो विद्याचार वर्णाश्रमवतो वरीयसौ न बहुमन्येत स मृतक एव मृत्वा क्षारकर्दमे निरये वाक्षिरा निपातितो दुरन्ता यातना ह्यश्नुते ये त्विह वै पुरुषाः पुरुषमेधेन यजन्ते याश्च स्त्रियो नृपशूना खादन्ति तांश्च ते पशव इव निहता यमसदने यातयन्तो रक्षोगणाः सौनिका इव स्वधिति नावदायासृक पिबन्ति नृत्यन्ति च गायन्ति च हृष्यमाना यथेह पुरुषादाः ये त्विह वा अनागसोरण्ये ग्रामे वा वैश्रम्भ कैरूप श्रितानुप विश्रम्भय्य जिजीविषून शूल सूत्रादि पूर्व प्रोतान् क्रीडनकतया यातयन्ति तेऽपि च पेत्य यमयातनासु शूलादिषु प्रोतात्मानः क्षुत्रिभ्यां चाभियतः कंकवटादिभिश्चेतस्ततस्तिग्म तुण्डैराहन्यमाना आत्मशमलं स्मरन्ति ये त्विह वै भूतान्युद्वेजयन्ति नरा उल्बणस्वभावा यथा दन्दशूकास्तेऽपि प्रेत्य नरके दन्दशूकाख्ये निपतन्ति यत्र नृप दन्दशूकाः पञ्चमुखाः सप्तमुखा उपसृत्य ग्रसन्ति यथा विलेशयान् ये त्विह वा अन्धावट कुशूल गुहादिषु भूतानि निरुन्धन्ति तथा मुत्र तेष्वै वोपवेश्य सगरेण वह्निना धूमेन निरुन्धन्ति यस्त्विह वा अतिथीन् भ्यागतान् वा गृहपति रसकृदुप गतमन्युर्दिधक्षुरिव पापेन चक्षुषा निरीक्षते तस्य चापि निरये पापदृष्टे रक्षिणी वज्रतुण्डा वृद्धाः कंककाकवटादयः प्रशयोरुबलादुत्पाटयन्ति
यस्त्विह वा आढ्याभिमतिर्हङ्कृतिस्तिर्यक्प्रेक्षणः सर्वतो विशङ्की अर्थव्ययनाश चिन्तया परिशुष्य मान हृदय वदनो निवृत्ति मन वगतो ग्रह इवार्थम विरक्षति स चापि कृत्य तदुत्पादनोत्कर्षण संरक्षण समल ग्रहः सूची मुखे नरके निपतति यत्र ह वित्तग्रहं पाप पुरुषं धर्मराज पुरुषा वायका इव सर्वतो अंगेषु सूत्रैः परिवयन्ति एवं विधा नरका यमालये सन्ति शतशः सहस्रशस्तेषु सर्वेषु च सर्व एवाधर्मवर्तिनो ये केचिदि होदिता अनुदिताश्चावनिपते पर्यायेण विशन्ति तथैव धर्मानुवर्तिन इतरत्र इह तु पुनर्भवेत उभयशेषाभ्यां निविशन्ति निवृत्तिलक्षणमार्ग आदावेव व्याख्यातः एतावाने माण्डकोशौ यश्चतुर्दशधा पुराणेषु विकल्पित उपगीयते यत् भगवतो नारायणस्य साक्षान् महापुरुषस्य स्थविष्ठं रूपमात्म मायागुणमय मनुवर्णितमादृतः पठति शृणोति श्रावयति स उपगेयं भगवतः परमात्मनो ग्राह्यामपि श्रद्धा भक्ति विशुद्ध बुद्धिर्वेद श्रुत्वा स्थूलं तथा सूक्ष्मं रूपं भगवतो यतिः स्थूले निर्जितमात्मानं शनैः सूक्ष्मं धिया नयेदिति भूद्वीपवर्षसरिदद्रिनभः समुद्रपातालदिङ् नरकभागणलोकसंस्था गीतामया तव नृपाद भूतमीश्वरस्य स्थूलं वपुः सकलजीवनिकायधाम इति श्रीमद्भागवते महापुराणे वैयाशिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां पञ्चमस्कन्धे नरकानुवर्णनं नाम षड्विंशोऽध्यायः इति पञ्चमः स्कन्धः समाप्तः। हरिः ओम् तत्सत्। ॐ श्री परमात्मने नमः। षष्ठः स्कन्धः अथ प्रथमोऽध्यायः। राजोवाच निवृत्तिमार्गः कथित आदौ भगवता यथा क्रमयोगोपलब्धेन ब्रह्मणा यद संसृतिः प्रवृत्तलक्षणश्चैव त्रैगुण्यविषयो मुने योऽसावलीन प्रकृतेर्गुणसर्गः पुनः पुनः अधर्मलक्षणानाना नरकाश्चानुवर्णिताः मन्वन्तरश्च व्याख्याता आद्यः स्वायम्भुवो यतः प्रियव्रतोत्तानपदोर्वंशस्तच्चरितानि च द्वीपवर्षसमुद्रात्रे नद्युद्यानवनस्पतीन् धरामण्डलसंस्थानं भागलक्षणमानतः ज्योतिषां विवराणां च यथेदमसृजद्विभिः अधुनेह महाभाग यथैव नरकान्नरः नानोग्रया तन्नान्ये या तन्मे व्याख्यातुमर्हसि। श्रीशुक उवाच न चेदिहेवापचितिं यथा हंसः कृतस्य कुर्यान्मन उक्तिपाणिभिः ध्रुवं स वै प्रेत्य नरकानुपैति ये कीर्तिता मे भवतस्तिग्मयातनाः तस्मात् पुरैवास्विह पापनिष्कृतौ यतेतमृत्योरविपिद्यथात्मना दोषस्य दृष्ट्वा गुरुलाघवं यथा भिषक्चिकित्सेतरुजां निदानवित्। राजोवाच दृष्टश्रुताभ्यां यत् पापं जानन्नप्यात्मनो हितं करोति भूयो विवशः प्रायश्चिन्मथो कथम् क्वचिन्निवर्तते भद्रात् क्वचिच्चरति तत्पुनः प्रायश्चित्तमतो पार्थं मन्ये कुञ्जरशौचवत्। श्रीशुक उवाच कर्मणा कर्मनिर्हारो न ह्यान्तिक इष्यते अविद्वदधिकारित्वात् प्रायश्चितं विमर्शनम् नाश्नतः पथ्यमेवान्नं व्याधयोऽभिभवन्ति हि एवं नियमकृद्राजन् शनैः क्षेमाय कल्पते तपसा ब्रह्मचर्येण शमेन च दमेन च
त्यागेन सत्यशौचाभ्यां यमेन नियमेन च देहवागबुद्धिज्जं धीरा धर्मज्ञः श्रद्धयान्विताः क्षिप्त्यघं महदपि वेणुगुल्ममिवानलः केचित् केवलया भक्त्या वासुदेवपरायणाः अघं धुन्वन्ति कास्नेर्येन् निहारमिव भास्करः न तथा यघवान् राजन् पूयेतत्तपादिभिः यथा कृष्णार्पितप्राणस्तत्पूरुषनिषेवया सध्रीचीनो ह्ययं लोके पन्थाः क्षेमो कुथो भयः सुशीलाः साधवो यत्र नारायणपरायणाः प्रायश्चित्तानि जीर्णानि नारायणपराङ्मुखम् न निःपुनन्ति राजेन्द्र सुराकुम्भमिवापगाः सकृन्मनः कृष्णपदारविन्दयोर्निवेशितं तद्गुणरागियेरिह न ते यमं पाशभृतश्च तद्भटान् स्वप्नेऽपि पश्यन्ति हि चीर्णनिष्कृताः अत्र चोदाहरन्तीं मितिहासं पुरातनं दूतानां विष्णुयमयोः संवादस्थं निबोध मे कान्यकुब्जे द्विजः कश्चित् श्रीपतिरजामिलः नाम्ना नष्टसदाचारो दास्यासंसर्गदूषितः वन्द्यक्षकेतवैश्चोर्यैर्ये गर्हितामृत्तिमास्थितः बिभ्रत्कुटुम्बमशुचिर्यातयामास देहिनः एवं निवसतस्तस्य लालयानस्य तत्सुतान् कालोऽत्यद्गानमहान् राजन् नष्टासीत्यायुषः समाः तस्य प्रवयसः पुत्रा दश तेषां तु यो वमः बालो नारायणो नाम्ना पुत्रोश्च दयितो भृशम् स बद्धहृदयस्तस्मिन् नभके कलभाषिणी निरीक्षमाणस्तल्लीलां मुमुदे जरठो भृशम् भुञ्जानः प्रबिबन् खादन् बालकस्नेहयन्त्रितः भोजयन् पाययन् मूढो न वेदागतमन्तकम् स एवं वर्तमानोऽज्ञो मृत्युकाल उपस्थिते मतिं चकारतनये बाले नारायणाह्नवे स पासहस्तान् स्त्रीन् दृष्ट्वा पुरुषान् भृशदारुणान् वक्रतुण्डानुध्वरोम्ल आत्मानं नुतुमागतान् दूरे क्रीडनकासक्तं पुत्रं नारायणाभयम् प्लावितेन स्वेरोच्चैर्राजुहावाकुलेन्द्रियः निशम्य प्रियमाणस्य ब्रुवतो हरिकीर्तनं भर्तुर्नाम महाराज पार्षदः सहसापतन् विकर्षतोऽन्तर्हृदयात् श्रीपतिमजामिलं यमप्रेष्यान् विष्णुदूता वारयामसुरोजसा ऊचुर्निषेधितांस्तांस्ते दैवस्पुरः सराः केयूयं प्रतिषिद्धारो धर्मराजस्य शासनम् कस्य वा कुत आयातः कस्मादस्य निषेधथ किं देवा उपदेवा वा यूयं किं सिद्धसत्तमाः सर्वे पद्मपलाशाक्षाः पीतकोशेयवाससः किरीटिनः कुण्डलिनो लसत्पुष्करमालिनः सर्वे च नूत्नवयसः सर्वे चारुचतुर्भुजाः धनुर्निसङ्गासि गदा शङ्खचक्राम्बुजश्रियः दिशो वितिमिरालोकाः कुर्वन्तः स्वेन रोचिसा किमर्थं धर्मपालस्य किङ्करान्नो निषेधथ श्रीशुक उवाच इत्युक्ते यमदूतैस्तैर्वासुदेवोक्तकारिणः तान् प्रत्यूचुः प्रहस्येदं मेघनिर्ह्यादया गिरा विष्णुदूता ऊचुः यूयं वै धर्मराजस्य यदि निर्देशकारिणः ब्रूतधर्मस्य नस्तत्त्वं यच्च धर्मस्य लक्षणम् कथं सिद्ध्यते दण्डः किं वास्य स्थानमीप्सितम् दण्ड्याः किंकारिणः सर्वे आहोस्वित्कतिचिन्नृणाम् यमदूता ऊचुः
वेदप्रणिहितो धर्मो ह्यधर्मस्तद्विपर्ययः वेदो नारायणः साक्षात् स्वयंभूरिति शुश्रुम येन स्वाधाम्यमीभावा रजः सत्त्वतमो मयाः गुणनामक्रियारूपैर्विभाव्यन्ते यथा तथम् सूर्योऽग्निः खं मरुद्गावः सोमः सन्ध्याहनीदिशः कं कुः कालो धर्म इति हेते देह्यस्य साक्षिणः एतैरधर्मो विज्ञातः स्थानं दण्डस्य युज्यते सर्वे कर्मानुरोधेन दण्डमर्हन्ति कारिणः सम्भवन्ति हि भद्राणि विपरीतानि चानघाः कारिणां गुणसङ्गोऽस्ते देहवान् न ह्यः कर्मकृत् येन यावान्यथा धर्मो वेह समीहितः स एव तत्फलं भुङ्क्ते तथा दावदमुत्र वै यथेह देवप्रवरास्त्रैर्विध्यमुपलभ्यते भूतेषु गुणवैचित्र्या तथान्यत्रानुमीयते वर्तमानोऽन्ययो कालो गुणाभिज्ञापको यथा एवं जन्मान्ययोरेतद् धर्माधर्मनिदर्शनम् मनसैव पुरे देवः पूर्वरूपं विपश्यते अनुमीमांसते पूर्वं मनसा भगवानजः यथा यस्तमसा युक्त उपास्ते व्यक्तमेव हि न वेद पूर्वमपरं नष्टजन्मस्मृति तथा पञ्चभिः कुरुते स्वार्थान् पञ्चवेदात पञ्चभिः एकस्तु षोडशेन्द्रियेण स्वयं सप्तदशोऽश्नुते तदेतत् षोडशकलं लिङ्गं शक्तित्रयं महत् धत्तेनु संसृतिं पुंसिं हर्षशोकभयार्तिदाम् दैह्यज्ञोजितषड्वर्गो नेच्छन् कर्माणि कार्यते कोशकार इवात्मानं कर्मणा छाद्यमुह्यते न हि कश्चित् क्षणमपि जातुतिष्ठत् कर्मकृत् कार्यते ह्यवसः कर्म गुणः स्वाभाविकैर्बलात् लब्ध्वा निमित्तमव्यक्तं व्यक्ताव्यक्तं भवत्युत यथा योनि यथा बीजं स्वभावेन बलीयसा एष प्रकृतिसङ्गेन पुरुषस्य विपर्ययः आसीत स एव न चिराद ईश सङ्गाद्विलीयते अयं हि श्रुतसम्पन्नः शीलवृत्तगुणालयः धृतव्रतो मुदुर्दान्तः सत्यवान् मन्त्रविच्छुचिः गुर्वज्ञतिथिवृद्धानां शुश्रूषुर्निरहङ्कृतः सर्वभूतसुहृतात् साधुर्मितवागनसूयकः एकदासो वनं यातः पितृसन्देशकृद्विजः आदाय तत आवृत्तः फलपुष्पसमितकुशान् ददर्शकामिनं कञ्चित् क्षूद्रं सह भुजिष्यया पीत्वा च मधुमैरेयं मदाघूर्णितनेत्रया मत्तया विश्लथीन्वा व्यपेतं निरपत्रपं क्रीडन्तमनुगायन्तं हसन्तमनयान्तिके दृष्ट्वा तां कामलिप्तेन बाहुना परिरम्भितां जगामहृच्छयवशं सहसैव विमोहितः स्तम्भयन्नात्मनात्मानं यावत् सत्त्वं यथा श्रुतं न शशाक समाधातुं मनोमदनवेपितम् तस्मिन्मितस्मरव्याज ग्रहग्रस्तो विचेतनः तामेव मनसा ध्यायन् स्वधर्माद्विररामः तावेव तोषयामास पितृयेणार्थेन यावता ग्राम्यैर्मनोरमहि कामैः प्रसीदेत यथा तथा विप्रां सभार्यामाप्रोढां
कुले महति लम्भिताम् विससर्जाचिरात् पापः स्वैरिण्यापाङ्गविद्वधिः यतस्ततश्चोपनिन्ये नान्यतोऽन्यायतो धनम् वभारास्यः कुटुम्बिन्याः कुटुम्बं मन्दधीरयम् यदसोऽशास्त्रमुल्लङ्घ्य स्वैरचार्यार्यगर्हितः अवर्तत चिरं कालमघायुरसुचिर्मलात् तत एनं दण्डपाणेः सकाशां कृतकिल्बिषम् नेष्यामो कृतनिर्वेशम् यत्र दण्डेन शुध्यते। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे जामिलोपाख्याने प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः। श्रीशुक उवाच एवं ते भगवद्दूता यमदूताभिभाषितम् उपधार्याथ तान् राजन् प्रत्याहुर्नयकोविदाः। विष्णुदूता ऊचुः अहो कष्टं धर्मदृशा मधर्मः स्पृशते सभाम् यत्र दण्डेष्वपापेषु दण्डो यर्ध्रियते वृथा प्रजानां पितरो ये च शास्तारः साधवः समाः यदि स्यातेषु वैषम्यं कं यान्ति शरणं प्रजाः यद्यदाचरति श्रेया नितरस्तत्तदीहते स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते यस्याङ्के शिर आधाय लोकः स्वपिति निर्वृतः स्वयं धर्ममधर्मं वा न हि वेद यथा पशुः स कथं न्यर्पितात्मानं कृतमेत्रमचेतनम् विश्रम्भणीयो भूतानां सघृणो द्रोग्धुमर्हति अयं हि कृतनिर्वेशो जन्मकोट्यं हसामपि यद्व्याजहारविवशो नाम स्वस्त्ययनं हरे एतेनैव ह्यगोनस्य कृतं स्यादघनिष्कृतं यदा नारायणायेति जगाद चतुरक्षरम् स्तेनः सुरापो मित्रधृग ब्रह्महा गुरुतल्पगः स्त्रीराजपितृगोहान्त ये चापातकिनो परे सर्वेषामप्यघवताम् इदमेव सुनिष्कृतम् नामव्याहरणं विष्णोर्यतस्तद्विषया मतिः न निष्कृतैरुदितैर्ब्रह्मवादिभिस्तथा विशुद्ध्यत्यघवान् व्रतादिभिः यथा हरेर्नामपदैरुदाहृतैस्तदुत्तमश्लोकगुणोपलम्भकम् नैकान्तिकं तद्धि कृतेऽपि निष्कृते मनः पुनर्धावति चेतसत्पथे तत्कर्म निर्हारमभीप्स्यतां हरेर्गुणानुवादः खलु सत्त्वभावनः अथैनामापनयत्कृता शेषाघनि निष्कृतम् यदसो भगवन्नाम म्रियमाणः समग्रहीत् साङ्केत्यं पारिहास्यं वा स्तोभं हेलनमेव वा वैकुण्ठनामग्रहणं शेषाघहरं विदुः पतितः स्खलितो भग्नः सन्दस्तस्तप्त आहतः हरिरित्यवशेनाः पुमान्नारहति यातनाम् गुरुणां च लघूनां च गुरुणी च लघूनि च प्रायश्चित्तानि पापानां ज्ञात्वोक्तानि महर्षिभिः तैस्तान्यघानि पूयन्ते तपोदानजपादिभिः नामधर्मजं तदधृदयं तदपीशाङ्घ्रिसेवया अज्ञानादथवा ज्ञानाद् उत्तमश्लोकनामयत् सङ्कीर्तितमघं पुंसो दहेदे दधो यथा नलः यथा गदं वीर्यतमं मुपयुक्तं यदृच्छया अजानतोऽप्यात्मगुणं कुर्यान्मन्त्रोऽप्युदाहृतः श्रीशुक उवाच त एवं सुविनिर्णीय धर्मं भागवतं नृप
तं याम्यपाशा निर्मुच्य विप्रमृत्योरमुमुचन् इति प्रत्युदितायाम्या दूतायात्वा यमान्तिके यमराज्ञे यथा सर्व मा च चक्षुररिन्दम द्विजः पाशाद्विनिर्मुक्तो गतभिः प्रकृतिं गतः ववन्दे शिरसा विष्णोः किङ्करान् दर्शनोत्सवः तं विवक्षुमभिप्रेत्य महापुरुषकिङ्कराः सहसा पश्यतस्तस्य तत्रान्तर्दधिरे नघ अजामिलोऽप्यथा कर्ण्य दूतानां यमकृष्णयोः धर्मं भागवतं शुद्धं त्रैविद्यं च गुणाश्रयम् भक्तिमान् भगवत्याशु माहात्म्यश्रवणाद्धरे अनुतापो महानासीत् स्मरतो शुभमात्मनः अहो मे परमं कष्टं भूतविजितात्मनः येन विप्लावितं ब्रह्म वृषल्यां जायतात्मना धिङ्मां विगर्हितं सद्भिर्दुष्कृतं कुलकज्जलं हित्वा बालां सतीं योऽहं सुरापामसतीमगाम् वृद्धावनाथौ पितरौ नान्यबन्धुतपस्विनौ अहो मयाधुना त्यक्ता वकृतज्ञेन नीचवत् सोऽहं व्यक्तं पतिष्यामि नरकेभ्यः दारुणे धर्मघ्ना कामिनो यत्र विन्दन्ति यमयातनाः किमिदं स्वप्न आहोस्वित् साक्षाद्दृष्टमिहाद्भुतम् क्व याता अद्य ते ये मां व्यकर्षन्पाशपाणयः अथ ते क्व गता सिद्धाः चत्वारश्चारुदर्शनाः व्यमोचयन्नीयमानं बद्ध्वा पाशे रथो भुवः अथापि मे दुर्भगस्य विबुधोत्तमदर्शने भवितव्यं मङ्गलेन येनात्मा मे प्रसीदति अन्यथा म्रियमाणस्य नाशुचे वृषलीपते वैकुण्ठनामग्रहणं जिह्वा वक्तुमिहार्हते क्वचाहं चितवः पापो ब्रह्मग्नो निरपत्रपः क्व च नारायणेयेत भगवन्नाम मङ्गलम् सोऽहं तथा यतिष्यामि यत चित्तेन्द्रियानिलः यथा न भूय आत्मान मन्धे तमसि मज्जये विमुच्यतमिमं बन्धं विद्याकामकर्मजम् सर्वभूतसुहृच्छान्तो मैत्रः करुण आत्मवान् मोचये ग्रस्तमात्मानं योषिन्मय्यात्ममायया विक्रीडितो ययेवाहं क्रीडामृग इवाधमः ममाहमिति देहादौ हित्वा मिथ्यार्थधिर्मतिं धास्ये मनो भगवते शुद्धं तत्कीर्तनादिभिः श्रीशुक उवाच इति जातस्य निर्वेदः क्षणसङ्गेन साधुषु गङ्गाद्वारमुपेयाय मुक्तसर्वानुबन्धनः स तस्मिन् देवसदन आसीनो योगमाश्रितः प्रत्याहृतेन्द्रियग्रामो युयोज मन आत्मनि ततो गुणेभ्य आत्मानं वियुज्यात्मसमाधिना युयुजे भगवद्नामी ब्रह्मण्यनुभवात्मनि ह्यर्ह्युत्पारतधीस्तस्मिन् नद्राक्षितपुरुषान् पुरः उपलभ्योपलब्धान् प्राग्वन्दे शिरसा द्विजः हित्वा कलेवरं तीर्थे गङ्गायां दर्शनादनु सद्यः स्वरूपं जगृहे भगवत्पार्श्ववर्तिनां साकं विहाय सा विप्रो महापुरुषकिङ्करे हेमं विमानमारुह्य ययो यत्र श्रियः पतिः
एवं स विप्लावित सर्वधर्मा दास्यः पतिः पतितो गर्ह्यकर्मणा निपात्यमानो निरये हतव्रतः सद्यो विमुक्तो भगवन्नाम गृह्णन् नातः परं कर्म निबन्धकृन्तनं मुमुक्षतां तीर्थपदानुकीर्तनात् न यत् पुनः कर्मसु सज्जते मनो व्रजस्तमोभ्यां कलिलं ततोऽन्यथा य एवं परमं गुह्यम् इतिहासमघापहम् शृणुयात् श्रद्धया युक्तो यश्च भक्त्यानुकीर्तयेत् न वै स नरकं याति नेक्षितो यमकिङ्करैः यद्यप्यमङ्गलो मर्त्यो विष्णुलोके महीयते म्रियमाणो हरिर्नाम गृह्णन् पुत्रोपचारितम् अजामिलोऽप्यगाद्धाम किं पुनः श्रद्धया गृह्णन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे जामिलोपाख्याने द्वितीयोऽध्यायः। अथ तृतीयोऽध्यायः। राजोवाच निशम्य देवः स्वभटोपवर्णितं प्रत्याह किं तान् प्रति धर्मराजः एवं हताज्ञो विहितान् मुरारेर्नैदेशिकैर्यस्य वशे जनोऽयम् यमस्य देवस्य न दण्डभङ्गः कुतश्च नरसे श्रुतपूर्व आसीत् एतन्मुने वृश्चति लोकसंशयम् न हि त्वदन्य इति मे विनिश्चितम्। श्रीशुक उवाच भगवतपुरुषे राजन् याम्यः प्रतिहतोद्यमाः पतिं विज्ञापयामासुर्यमं संयमनीपतिं यमदूता ऊचुः कति सन्तीह शास्तारो जीवलोकस्य वै प्रभो त्रैविध्यं कुर्वतः कर्म फलाभिव्यक्तिहेतवः यदीशुर्बहवो लोके शास्तारो दण्डधारिणः कस्य स्यातां न वा कस्य मृत्युश्चामृतमेव वा किन्तु शास्त्रि बहुत्वे स्याद् बहूनामिह कर्मिणां शास्त्रित्वमुपचारो हि यथा मण्डलवर्तिनाम् अतस्त्वमेको भूतानां शेश्वराणामधीश्वरः शास्ता दण्डधरो नृणां शुभाशुभविवेचनः तस्य ते विहतो दण्डो न लोके वर्ततेऽधुना चतुर्भिरद्भुते सिद्धैराज्ञाते विप्रलम्भिता नीयमानां तवादेशात् स्माभिर्यातनागृहान् व्यमोचयन् पातकिनं छित्त्वा पाशान् प्रसह्यते तांस्ते वेदितुमिच्छामो यदि नो मन्यसे क्षमं नारायणेत्यभिहिते मा वैरित्याययद्रुतम्। श्रीशुक उवाच इति देवः सः आपृष्टः प्रजासंयमनो यमः प्रीतः स्वदूतान् प्रत्याह स्मरन् पादाम्बुजं हरेः। यम उवाच परो मदन्यो जगतस्तस्थुखश्च ओतं प्रोतं पटवद्यत्र विश्वं यदंशतोऽस्य स्थितिजन्मनाशा नश्यो तवद्यस्य वशे च लोकः यो नामभिर्वाचि जनान्निजायां बध्नाति तन्त्यामिव दामभिर्गाः यस्मै बलिं त इमे नाम कर्म निबन्धबद्धाश्चकिता वहन्ति अहं महेन्दो निरतिः प्रचेता सोमोऽग्निरीशः पवनोर्कविरिञ्च आदित्य विश्वे वसवोऽथ साध्या मरुद्गणा रुद्रगणा शसिद्धा
अन्ये च ये विश्वसृजो मरेषा भृग्वादयोस्पृष्टरजस्तमस्काः यस्येहितं न विदुस्पृष्टमायाः सत्त्वप्रधाना अपि किं ततोऽन्ये यं वै न गोभिर्मनसा सुभिर्वा हृदा गिरा वा सुभृतो विचक्षते आत्मानमन्तिर्हृदि सन्तमात्मनां चक्षुर्यथेवा कृतयस्ततः परम् तस्यात्मतन्त्रस्य हरेरधीशितुः परस्य मायाधिपतेर्महात्मनः प्रायेण दूता इह वै मनोहराश्चरन्ति तद्रूपगुणस्वभावाः भूतानि विष्णोः सुरपूजितानि दुर्दर्शलिङ्गानि महाद्भुतानि रक्षन्ति तद्भक्तिमतः परेभ्यो मत्तश्च मत्र्यानथ सर्वतश्च धर्मं तु साक्षात् भगवत्प्रणीतं न वै विदुर्ऋषयो नापि देवः न सिद्धमुख्या असुरा मनुष्याः कुतश्च विद्याधरचारणादयः स्वयंभुर्नारदः शम्भुः कुमारः कपिलो मनुः प्रह्लादो जनको भीष्मो बलिर्व्यासकिर्वयम् द्वादशेतैर्विजानीमो धर्मं भागवतं भटाः गुह्यं विशुद्धं दुर्बोधं यं ज्ञात्वामृतमश्नुते एतावानेव लोकेऽस्मिन् पुंसां धर्मः परस्मृतः भक्तियोगो भगवते तन्नाम गृह्णादिभिः नामोच्चारणमाहात्म्यं हरेः पश्यत पुत्रकाः अजामिलोऽपि येनैव मृत्युपाशादमुच्यत एतावतालमघनिर्हरणाय पुंसां सङ्कीर्तनं भगवतो गुणकर्मनाम्नां विकृष्य पुत्रमघवान् यदजामिलोऽपि नारायणेति म्रियमाण इयाय मुक्तिं प्रायेण वेद तदिदं न महाजनोऽयं देव्या विमोहितमतिर्बतमाययालं त्रय्यां जडीकृतमतिर्मधुपुष्पितायां वैतानिके महति कर्मणि युज्यमानाः एवं विमृश्य सुधियो भगवत्यनन्ते सर्वात्मना विदधते खलु भावयोगम् ते मे न दण्डमर्हन्त्यथ यद्यमीषां स्यात्पातकं तदपि हन्त्युरुगायवादः ते देवसिद्धपरगीतपवित्रगाथा ये साधवः समदृशो भगवत्प्रपन्नाः तान्नोपसीदत हरेर्गदयाभिगुप्तान् नेषां वयं न च वयः प्रभवाम दण्डे तानानयध्वमसतो विमुखान् मुकुन्द पादारविन्दमकरन्दरसादजस्रम् निष्किञ्चने परमहंसकुले रसज्ञैर्जुष्टाद्गृहे निरयवर्त्मनि बद्धतृष्णान् जिह्वा न वक्ति भगवद्गुणनामधेयं चेतश्च न स्मरति तच्चरणारविन्दम् कृष्णाय नो नमति यच्छिर एकदापि तानानयध्वमसतो कृतविष्णुकृत्यान् तत्क्षम्यतां स भगवान् पुरुषः पुराणो नारायणः स्वपुरुषैर्यदसत्कृतं न स्वानामहो न विदुषां रचिताञ्जलीनां क्षान्तिर्गरीयसि नमः पुरुषाय भग्ने तस्मात् सङ्कीर्तनं विष्णोर्जगन्मङ्गलमन्हसां महतामपि कौरव्य विद्धेकान्तिकनिष्कृतिं शृण्वतां गृणतां वीर्यान् युद्धमानि हरेर्मुहुः यथा सुजातया भक्त्या शुद्धयेनात्मव्रताधिभिः कृष्णाङ्घ्रिपद्ममधुलिन् पुनर्विसृष्ट मायागुणेषु रमते वृजिनावहेषु अन्यस्तु कामहत आत्मरजप्रमारस्तूमी हते कर्म यत एव रजः पुनः स्यात्
इत्थं शभर्तृगतितं भगवन्महित्वं संस्मृत्य विस्मितधियो यमकिङ्करास्ते नैवाच्युताश्रयजनं प्रतिशङ्कमाना द्रष्टुं च बिभ्यति ततः प्रभृति स्म राजन् इतिहासमिमं गुह्यं भगवान् कुम्भसम्भव कथयामास मलया आसीनो हरिमर्चयन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे यमपुरुषसंवादे तृतीयोत्सवः। अथ चतुर्थोऽध्यायः। राजोवाच देवासुरनृणां सर्गो नागानां मृगपक्षिणां सामासिकस्त्वया प्रोक्तो यस्तु स्वायम्भुवेन्तरे तस्यैव व्यासमिच्छामि ज्ञातुं ते भगवान् यथा अनुसर्गं यया शक्त्या ससर्ज भगवान् परः। सूत उवाच इति सम्प्रश्नमाकर्ण्य राजर्षेर्बादरायणिः प्रतिनन्द्य महायोगी जगादमुनिसत्तमाः। श्रीशुक उवाच यदा प्रचेतसः पुत्रा दश प्राचीनबर्हिषः अन्तः समुद्रादुन्मग्ना ददृशुर्गां द्रुमैर्वृताम् द्रुमेभ्यः क्रुध्यमानास्ते तपोदीपितमन्यवः मुखतो वायुमग्निं च ससृजुस्तद्धिधक्षया ताभ्यां निर्दयमानास्तान् उपलभ्य कुरुद्वः। राजोवाच महान् सोमो मन्युं प्रशमयन्निव मां द्रुमेभ्यो महाभागा दीनेभ्यो द्रोधुमर्हथ विवर्ध यशवो यूयं प्रजानां पतयः स्मृताः। अहो प्रजापतिपतिर्भगवान् हरिरव्ययः वनस्पतिनोषधीश्च संसर्जोर्जमिषं विभु अन्नं चराणामचरा ह्यपदः पादचारिणाम् अहस्ताहस्तयुक्तानां द्विपदां च चतुष्पदः यूयं च पित्रान् वादिष्टा देवदेवेन चानघा प्रजासर्गा हि कथं वृक्षान् निर्दग्धुमर्हथ आतिष्ठत सतां मार्गं कोपं यच्छत दीपितं पित्रा पितामहेनापि जुष्टं वः प्रपितामहै तोकानां पितरो बन्धुर्दृशो पक्ष्मश्रियापतिः पतिः प्रजानां भिक्षूणां गृह्यज्ञानां बुधस्पृहित् अन्तर्देहेषु भूतानाम् आत्मास्ते हरिरीश्वरः सर्वं तद्धिष्ण्यमीक्ष्मध्वम् एवं वस्तोषितो ह्यसौ यः समुत्पतितं देह आकाशान्मन्युमुल्बणम् आत्मजिज्ञासया यच्छेत् स गुणानतिवर्तते अलं दग्धैर्द्रुमैर्दीने खिलानां शिवमस्तु वः वार्क्षी हेषावरा कन्या पतिं त्वे प्रतिगृह्यताम् इत्यामन्त्र्यवरारोहां कन्यामाप्सरसीं नृप सोमो राजा ययौ दत्त्वा ते धर्मेणोपयेमिरे तेभ्यस्तस्यां समभवत्तक्षः प्राचेतसः किल यस्य प्रजा विसर्गेण लोका आपुरितास्त्रयः यथा ससर्ज भूतानि दक्षो दुहित्रिवत्सलः रेतसा मनसा चैव तन्ममावहितः शृणु मनसेवासृजत्पूर्वं प्रजापतिरिमाः प्रजाः देवासुरमनुष्यादीन् नभस्थलजलौकसः तमप्रणीतमालोक्य प्रजासर्गं प्रजापतिः विन्ध्यपादानुपप्रज्य सोचरद्दुष्करं तपः तत्राघमर्षणं नाम तीर्थं पापहरं परम् उपस्पृश्यानुसवनं तपसातोषयद्धरिम् अस्तोषीद्धं स गुह्येन
भगवन्तमधोक्षजम् तुभ्यं तदभिधास्यामि कस्यातुष्यद् यतो हरिः प्रजापतिरुवाच नमः पराय वितथानुभूतये गुणत्रयाभासनिमित्तबन्धवे अदृष्टधाम्ने गुणतत्त्वबुद्धिर्भिर्वृत्तमानाय दधे स्वयंभुवे न यस्य सङ्ख्यं पुरुषो वेति सख्युः सखा वसन् वसतः पुरेऽस्मिन् गुणो यथा गुणिनो व्यक्तदृष्टे तस्मै महेशाय नमस्करोमि देहो सवोक्षा मनवो भूतमात्रा नात्मानमन्यं च विदुः परं यत् सर्वं पुमान् वेद गुणाश्च तद्यो न वेद सर्वज्ञमनन्तमीडे यदोपरामो मनसो नाम रूपस्य दृष्टस्मृतिसम्भ्रमोऽसात् य ईयते केवलया स्वसंस्थया हंसाय तस्मै शुचिसद्मने नमः मनीषिणोऽन्तर्हृदि सन्निवेशितं स्वशक्तिभिर्नवभिश्च त्रिविद्भिः वह्निं यथा दारुणि पाञ्चदश्यं मनीषया निष्कर्षन्ति गूढम् स वै ममाशेषविशेषमाया निषेधनिर्वाणसुखानुभूति स सर्वनामा स च विश्वरूपः प्रसीदतामनिरुक्तात्मशक्तिः यद्यन्निरुक्तं वचसा निरूपितं धियाक्षभिर्वा मनसा वोत यस्य मा भूत्स्वरूपं गुणरूपं हि तत्तत् स वै गुणापाय विसर्गलक्षणः यस्मिन् यतो येन च यस्य यस्मै यद्यो यथा कुरुते कार्यते च परावरेषां परमं प्राक्प्रसिद्धं तद्ब्रह्म तद्धेतुरनन्यदेकम् यच्छक्तयो वदतां वादिनां वै विवादसंवादभुवो भवन्ति कुर्वन्ति चैषां मुहुरात्ममोहं तस्मै नमोऽनन्तगुणाय भूम्ने अस्तीति नास्तीति च वस्तुनिष्ठ योरेकस्थयोर्भिन्नविरुद्धधर्मयोः अवेक्षितं किञ्चन योगसाङ्ख्ययोः समं परं ह्यनुकूलं बृहत्तत् योऽनुग्रहार्थं भजतां पादमूलमनामरूपो भगवाननन्तः नामानि रूपाणि च जन्म कर्मभिर्भेजे समह्यं परमः प्रसीदतु यः प्राकृतैर्ज्ञानपथैर्जनानां यथाशयं देहगतो विभाति यथा नीलः पार्थिवमाश्रितो गुणं स ईश्वरो मे कुरुतान्मनोरथम्। श्रीशुक उवाच इति स्तुता संस्तुवतः स तस्मिन्नघमर्षणे आविरासीत् कुरुश्रेष्ठ भगवान् भक्तवत्सलः कृतपादः सुपर्णांसे प्रलम्बाष्टमहाभुजः चक्रशङ्खस्य चर्मेषु धनुः पाशगदाधरः पीतवासा घनश्यामः प्रसन्नवदनेक्षणः वनमाला निवीताङ्गो लसत्श्रीवत्सकौस्तुभः महाकिरीटकटकः स्फुरन्मकरकुण्डलः काञ्चङ्गूलीयवलय नूपुराङ्गदभूषितः त्रैलोक्यमोहनं रूपं बिभ्रत्रिभुवनेश्वरः वृतो नारदनन्दाद्यः पार्षदः सुरयूथपैः स्तूयमानोऽनुगयद्भिः सिद्धगन्धर्वचारणे रूपं तन्महदाश्चर्यं विचक्ष्यागतसाध्वसः न नाम दण्डवद्भूमौ प्रहिष्टात्मा प्रजापतिः न किञ्चनोदीरयुतं शकततीव्रया मुदा आपूरितमनोद्वारैर्हरदिन्य इव निर्झरैः तं तथा वनतं भक्तं प्रजाकामं प्रजापतिं चित्तज्ञः सर्वभूतानाम् इदमाहज्जनार्दनः। श्रीभगवानुवाच प्राचेतस महाभाग संसिद्धस्तपसा भवान्
यच्छ्रद्धया मत्परया मयि भावं परं गतः प्रीतोऽहं ते प्रजानाथ यत्ते शोद्गृहणं तपः ममैष कामो भूतानां यद्भूयासुरविभूतयः ब्रह्मा भवो भवन्तश्च मनवो विबुधेश्वराः विभूतयो मम हेता भूतानां भूतहेतवः तपो मे हृदयं ब्रह्मस्तनुर्विद्या क्रियाकृतिः अङ्गानि क्रतवो जाता धर्म आत्मा सवः सुराः अहमेवासमेवाग्रे नान्यत् किञ्चान्तरं बहिः संज्ञानमात्रमव्यक्तं प्रसुप्तमिव विश्वतः मय्यनन्तगुणेनन्ते गुणतो गुणविग्रहः यदासी तत एवाद्यः स्वयंभू समभूदजः स वै यदा महादेवो मम वीर्योपबृंह्यतः मेनेऽखिलविवात्मान उद्यतः सर्वकर्मणि अथ मे भिहितो देवस्तपोतप्यत दारुणम् नम विश्वसृजो युष्मान् येनादावसृजद्विभुः एषा पञ्चजनश्याङ्ग दुहिता वै प्रजापतेः असिक्नीनाम पत्नीत्वे प्रजेश प्रतिगृह्यताम् मिथुनव्यवायधर्मस्त्वं प्रजासर्गमिमं पुनः मिथुनव्यवायधर्मिण्यां भूरिशो भावयिष्यसि तत्तोऽधस्तात् प्रजाः सर्वा मिथुनीभूय मायया मदीयया भविष्यन्ति हरिष्यन्ति च मे बलिम् श्रीशुक उवाच इत्युक्त्वामीशतस्तस्य भगवान् विश्वभावनः स्वप्नोपलब्धार्थ इव तत्रैवान्तर्दधे हरिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चतुर्थोऽध्यायः अथ पञ्चमोऽध्यायः श्रीशुक उवाच तस्यां स पाञ्चजन्यां वै विष्णुमायोपबृंहितः हर्यस्वसंज्ञानयुतं पुत्रा न जनयद्विभुः अपृथक् धर्मशीलास्ते सर्वे दाक्षायणा नृप पित्रा प्रोक्ताः प्रजासर्गे प्रतीचीं प्रययुर्दिशम् तत्र नारायण सरस्तीर्थं सिन्धुसमुद्रयोः संगमो यत्र सुमहन् मुनिसिद्धनिषेवितं तदुपस्पर्शनादेव विनिर्धूतमलाशया धर्मे पारमहंस्ये च प्रोत्पन्नं मतयोऽप्युत ते पिरे तप एवोग्रं पित्रादेशेन यन्त्रिताः प्रजाविवृद्धये यत्तान् देवर्षिस्तान् ददर्शः उवाच नाथ हर्यस्वाः कथं त्रयक्षत वै प्रजाः अदृष्टान्तं भुवो यूयं बालीशाबतपालकाः तथैकपुरुषं राष्ट्रं बिलं चादृष्टनिर्गमं बहुरूपां स्त्रियं चापि पुमांसं पुंश्चलीपतिम् नदीमुभयतो वाहां पञ्चाद्भुतं गृहम् क्वचिद्धंशं चित्रकथं क्षौरपप्यं स्वयं भ्रमिं कथं स्वपितुरादेशं विद्वांसो विपश्चितः अनुरूपमविज्ञाय अहो सर्गं करिष्यथ श्रीशुक उवाच तन्निशम्याथ हर्यस्वा औत्पत्तिकमनीषया वाचः कूटं तु देवर्षेः स्वयं विमम्रिसुर्धिया भुः क्षेत्रं जीवसंज्ञं यदनादिनिजबन्धनम् अदृष्ट्वा तस्य निर्वाणं किं सत्कर्मभिर्भवेत् एक ऐश्वरस्तुर्यो भगवानस्वाश्रयः परः तं दृष्ट्वा भवं पुंसः किं सत्कर्मभिर्भवेत् पुमाननेवैति यद्गत्वा बिलस्वर्गं गतो यथा प्रत्यग्धामाविद् इह किम सत्कर्मभिर्भवेत् नानारूपात्मनो बुद्धिः स्वैरिणीव गुणान्विता
तद्निष्ठागतस्येह किम सत्कर्मभिर्भवेत् तत्सङ्गभ्रंसितैश्वर्यम् संसरन्तम् कुभार्यवत् तद्गीतिरबुधस्येह किम सत्कर्मभिर्भवेत् सृष्टप्ययैकरीं मायाम् वेलाकूलान्तवेगिताम् मत्तस्य तामविज्ञस्य किम सत्कर्मभिर्भवेत् पञ्चविंशतितत्त्वानाम् पुरुषोद्भूतदर्पणम् अध्यात्मबुद्धस्येह किम सत्कर्मभिर्भवेत् ऐश्वरम् शास्त्रमुत्सृज्य बन्धमोक्षानुदर्शनम् विविक्तपदमज्ञाय किम सत्कर्मभिर्भवेत् कालचक्रम् भ्रमेस्तीक्ष्णम् सर्वम् निष्कर्षयज्जगत् स्वतन्त्रमबुद्धस्येह किम सत्कर्मभिर्भवेत् शास्त्रस्य पितुरादेशम् यो न वेद निवर्तकम् कथम् तदनुरूपाय गुणविश्रम्भ्युपक्रमेत् इति व्यवसिता राजन् हर्यस्व एकचेतसः त्रययुस्तम् परिक्रम्य पन्थानामनिवर्तनम् स्वरब्रह्मणि निर्भात ऋषिकेशपदाम्बुजे अखण्डम् चित्तमावैश्य लोकाननुचरन्मुनिः नाशम् निशम्य पुत्राणाम् नारदाच्छीलशालिनाम् अन्वतप्यत्कः शोचन् सुप्रजास्त्वम् शुचाम् पदम् स भूयः पाञ्चजन्याय मजेन परिशान्वितः पुत्रा न जनयद्दक्षः शबलाश्वानसहस्रशः तेऽपि पित्रा समादिष्टाः प्रजासर्गे धृतव्रताः नारायणसरो जग्मुर्यत्र सिद्धा स्वपूर्वजाः तदुपस्पर्शनादेव विनिर्धूतमलाशयाः जपन्तो ब्रह्म परमम् ते पुस्तेत्रमहत्तपः अभक्षा कतिचिन्मासान् कतिचिद्वायुभोजनाः आराधयन्मन्त्रमिममभ्यस्यन्तम् इडस्पतिम् ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धसत्त्वधिष्णाय महाहंसाय धीमहि इति तानपि राजेन्द्र प्रतिसर्गधियो मुनिः उपेत्य नारदः प्राह वाचः कूटानि पूर्ववत् दाक्षायणः संशृणुतो गदतो निगमम् मम आन्विच्छतानुपदवीम् भ्रातॄणाम् भाति वत्सलाः भ्रातॄणाम् प्रायणम् भ्राता यो नु तिष्ठति धर्मवेत् स पुण्यबन्धो पुरुषो मरुद्भिः सह मोदते एतावदुक्ता प्रययो नारदो मोघदर्शनः तेऽपि चान्वगमन्मार्गम् भ्रातॄणामेव मारिष सध्रीचीनम् प्रतीचीनम् परस्यानुपथम् गताः नाद्यापि ते निवर्तन्ते पश्चिमायामनीरिव एतस्मिन् काल उत्पातान् बहून् पश्यन् प्रजापतिः पूर्ववन्नारदकृतम् पुत्रनाशमुपासृणोत् चुक्रोधनारदायासौ पुत्रशोकविमूर्छितः देवर्षिमुपलभ्याः रोषाद्विस्फुररिताधरः दक्ष उवाच अहो असाधो साधूनाम् साधुलिङ्गेन नस्त्वया असाध्वकार्यर्भकाणाम् भिक्षोर्मार्गः प्रदर्शितः ऋणेस्त्रिभरमुक्तानाम् मीमांसितकर्मणाम् विघातः श्रेयसः पापः लोकयोरुभयोः कृतः एवं त्वम् निरनुक्रोशो बालानाम् मितिभिद्धरेः पार्षदमध्ये चरसे यशो हानिरपत्रपः ननु भागवता नित्यम् भूतानुग्रहकातराः हृते त्वाम् सौहृदघ्नम् वै वैरङ्करमवैरिणाम् नेत्थम् पुंसाम् विरागः स्यात् त्वया केवलिना मृषा मन्यसे यद्युपशमम् स्नेहपाशनिकृन्तनम् नानुभूय न जानाति पुमानविषयतीक्ष्णताम् निर्विद्येत स्वयं तस्मान् तथा भिन्नधिः परेः यन्नस्त्वम् कर्मसन्धानाम् साधूनाम् गृहमेधिनाम्
कृतवानासि दुर्मर्षं विप्रियं तव मर्षितम् तन्तु कृन्तन्यन्न स्वं भद्रमचरः पुनः तस्माल्लोकेषु ते मूढ न भवेद्भ्रमतः पदम् श्रीशुक उवाच प्रतिजग्राह तद्वाढम् नारदः साधु सम्मतः एतावान् साधुवादो हि तितिक्षेतेश्वर स्वयम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारदशापो नाम पञ्चमोऽध्यायः। अथ षष्ठोऽध्यायः। श्रीशुक उवाच ततः प्राचेतसोऽसिज्ञा मनुनीतः स्वयंभुवा षष्ठीं सञ्जनयामास दुहित्रिः पितृवत्सलाः दशधर्माय कायेन्दोर्द्विषट्तृणवदत्तवान् भूताङ्गिरः कृशाश्वेभ्यो द्वे चाक्ष्र्याय चापराः नामधेयान्यमूसां त्वं सापत्यानां च मे शृणु प्रियासां प्रसूतिप्रसवैर्लोका आपूरितास्त्रयः भानुर्लम्बा ककुब्जामिर्विश्वासाध्या मरुत्वते वसुर्मुहूर्ता सङ्कल्पा धर्मपत्न्यः सुतान् शृणु भानुस्तो देवऋषभ इन्द्रसेनस्ततो नृप विद्योत आसीलम्बायास्ततश्च स्तनयित्नवः ककुभ सङ्कटस्तस्य कीटकस्तनयो यतः भुवो दुर्गाणि जामेयः स्वर्गो नन्दिस्ततोऽभवत् विश्वे देवास्तु विश्वाय अप्रजास्तान् प्रचक्षते साध्वो गणस्तु साध्याय अर्थसिद्धस्तु तत्सुतः मरुत्वांश्च जयन्तश्च मरुत्वत्यां बभूवतुः जयन्तो वासुदेवांश उपेन्द्र इति यं विदुः मोहूर्तिका देवगणा मुहूर्तायाश्च जज्ञिरे ये वै फलं प्रयच्छन्ति भूतानां स्वस्वकालजम् सङ्कल्पायाश्च सङ्कल्पः कामः सङ्कल्पजः स्मृतः वसवोष्टौ वसो पुत्रास्तेषां नामानि मे शृणु द्रोणः पाणो ध्रुवोर्कोऽग्निर्दोषो वसुर्विभावसुः द्रोणस्याभिमतेः पत्न्या हर्षशोकभयादयः प्राणस्योर्जस्वती भार्या स आयुः पुरोजवः ध्रुवस्य भार्या धरणिर्सूता विविधा पुरः अर्कस्य वासना भार्या पुत्रास्तर्सादयः स्मृताः अग्निर्भार्या वसोद्धारा पुत्रा द्रविणकादयः स्कन्दश्च कृत्तिका पुत्रो ये विशाखादयस्ततः दोषस्य सर्वरीपुत्रः शिशुमारो हरेः कला वसोराङ्गीरसी पुत्रो विश्वकर्मा कृतिपतिः ततो मनुश्चाक्षुषो भूद विश्वे साध्या मनोसुताः विभावसोरसूतोषा व्युष्टं रोचिसमातपम् पञ्चयामोऽथ भूतानि येन जागृति कर्मसु सरूपासूतभूतस्य भार्या रुद्रांश्च कोटिशः रैवतोजौ भवो भीमो वाम उग्रो वृषाकपिः अजैकपादहिर्बुध्न्यो बहुरूपो महानिति रुद्रस्य पार्षदाश्चान्ये घोराभूतविनायकाः प्रजापतेरङ्गिरसः स्वधा पत्नी पितृनत् अथर्वाङ्गिरसं वेदं पुत्रत्वे चाकरोत्सति कृशाश्वोर्चिषि भार्यायां धूम्रकेशमजीजनत् धिषणायां वेदशिरो देवलं वयुनं मनुं ताक्षर्यस्य विनता कद्रुः पतङ्गी यामिनीति च पतङ्ग्यासूतपतगान् यामिनी शलभानथ सुपर्णासूतगरुणं साक्षाद्यज्ञेशवाहनं
सूर्यसूतमनूरुं च कुद्रूर्नागाननेकशः कृत्तिकादीनि नक्षत्रा निन्दोपत्न्यस्तु भारत दक्षशापातसो नप्त्यस्तासु यक्षग्रहार्दितः पुनः प्रसाद्यतं सोमः कलालेभेक्षयेदिताः शृणु नामानि लोकानां मातॄणां शङ्कराणि च अथ कश्यपपत्नीनां यत्प्रसूतमिदं जगत् अदितिर्दितिर्धनुः काष्ठा अरिष्टासुरसा इला मुनिः क्रोधवशा ताम्रा सुरभिसरमातिमिः तिमिर्यादो गणा आसन् स्वापदा सरमासुताः सुरभेर्महिषा गावो ये चान्ये द्विषफा नृपा ताम्रायाशेन गृध्राद्या मुनेरप्सरसां गणाः दन्दसूकादयः सर्पा राजन् क्रोधवशात्मजाः इलाया भूरुहा सर्वे यातु धानाश्च सौरसाः अरिष्टायाश्च गन्धर्वाः काष्ठाया द्विषफेतराः सुतादनोरेकषष्टिस्तेषां प्राधानिकान् शृणु द्विमूर्धा सम्बरोरिष्टौ हयग्रीवो विभावसुः अयो मुखा शङ्कुशिराः स्वरभानुः कपिलोरुणः पुलोमा वृषपर्वाच एकचक्रोऽनुतापनः धूम्रकेशो विरूपाक्षो विप्रचित्तश्च दुर्जयः स्वरभानो सुप्रभां कन्या मुवाहद्नमुचिः किल वृषपर्वणस्तु शर्मिष्ठां ययातिर्नाहुषो बली वैश्वानरसुतायाश्च चतस्राचारुदर्शनाः उपदानविहयशिरा पुलोमा कालका तथा उपदानवीं हिरण्याक्षः क्रतुर्हयशिरां नृपा पुलोमां कालकां च द्वै वैश्वानरसुतेतुकः उपयेमेथ भगवान् कश्यपो ब्रह्मचोदितः पोलोमाः कालकेयाश्च दानवा युद्धशालिनः तयोः षष्टिसहस्राणि यज्ञघ्नास्ते पितुः पिता जघान् सर्वगतो राजन् नेक इन्द्रप्रियङ्करः विप्रचित्तिः सिंहिकायां शतं चैकमजीजनत् राहुज्येष्ठं केतुशतं ग्रहत्वं य उपागतः अथातः श्रूयतां वंशो योदितेरनपूर्वशः यत्र नारायणो देवः स्वांशेनावतरद्विभुः विवस्वानर्यमा पूषा त्वष्टाथ सविता भगः धाता विधाता वरुणो मित्रः शुक्र उरुक्रमः विवस्वतः श्राद्धदेवं संज्ञासूयत वैमनुं मिथुनं च महाभागा यमं देवं यमिं तथा सैव भूत्वाथ बडवा नासत्यौ सुसुवे भुवि छायासनैश्चरं लेभे शावर्णिं च मनुं ततः कन्यां च तपतिं या वै बव्रे संवरणं पतिम् अर्यं नो मातृका पत्नी तयोश्चर्षणयः श्रुताः यत्र वै मानुषी जातिर्ब्रह्मणा चोपकल्पिता पूषानपत्यः विष्टादौ भग्नदन्तो भवत्पुरा योऽसौ दक्षाय कुपितं जहास विवृतद्विजः त्वष्टुर्दैत्यानुजा भार्या रचना नाम कन्यका सन्निवेशस्तयोर्जज्ञे विश्वरूपश्च वीर्यवान् तं बभ्रिरे सुरगणा स्वस्त्रियं द्विशतामपि विमतेन परित्यक्ता गुरुणाङ्गिरसेन यत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे षष्ठोऽध्यायः।